చదువుతుంది శ్రీమద్ భాగవతం దశమస్కందం అధ్యాయం 14. బ్రహ్మదేవుడు శ్రీకృష్ణ భగవానుని స్తుతించుట. బ్రహ్మస్తుతి. శ్రీ బ్రహ్మోవాచ నౌమిద్యతే ప్రవపుషే తడిదంబరాయ గుంజావతం సపరిపిచ్చల సన్ముఖాయ వన్యస్రచే కవలవేత్ర విశానవేణు లక్ష్మశ్రియే మృదుపతే పశుపాంగజాయ अस्यापि देववपुषो मदनुग्रहस्य स्वेच्छामयस्य न तु भूतमयस्य कोऽपि नेसे महित्ववसितुं मनसान्तरेण साक्षात् तवैव किमुतात्मा सुखानुभूते ज्ञाने प्रयासमुदपास्य नमन्त एव जीवन्ति सन्मुखरितां भवदीयवार्तां स्थाने स्थिता श्रुतिगतां तनुवाङ्मनोभिर् हे प्रायसो जतजितो व्यसित्रैस्त्रिलोक्याम् श्रेयस्मृतिं भक्तिमुदस्य ते विभो क्लिश्यन्ति ये केवलबोधलब्धये तेषामसौ क्लेशलये वसिष्यते नान्याद्यदा स्थूलतुषावघातिनाम् पूरेह भूमान् बहवोऽपि योगिनास् त्वद्धर्पितेह निजकर्मलब्धया विबुध्य भक्तैव कदोपनीतया प्रभेदिरेङ्गच्युतते गतिं पराम् तदापि भूमान् महिमा गुणस्य ते विभोतुमर्हत्यमलान्तरात्मभिः अविक्रयत्स्वानुभवदारूपतो ह्यनन्यबोध्यात्मतया न चान्यथा गुणात्मनस्तेऽपि गुणान् विमातुं हितावतीर्णस्य कैश्वरेस्य कालेन एर्वा विमितसुकल्पैर्भूपांसवः के मिहिकाद्युपासः तत्तेऽनुकम्पां सुसिमीक्षमाणो भुञ्जान एवात्मकृतं विपाकं रुद्ध्वाग्वपूर्भिर्विदधन्नमस्ते जीवेतयो मुक्तिपदे सदाय पश्ये समेनार्यमनन्ताध्ये परात्मनि त्वय्यपि मायि मायिनी मायं वितत्यक्षेतु मात्मवैभवं ह्याहं कियानैच्छमिवार्चिरग्नौ अत क्षमस्वाच्युतमे रजो भुवो ह्याजानतस्तत्त्वपृथगी समानिनः अजावलेपान्धतमोऽन्धचक्षुषा एषोऽनुकम्प्यो मयि नाधवानिति क्वाहं तमो महदहङ्कचराग्निवार्भो संवेष्टिताण्डघटसप्तवितस्तिकायः त्वेद्विग्विता विगणिताण्डपरानुचर्या वातद्वरोमविवरस्य च ते महित्वम् उत्क्षेपणं गर्भगतस्य पादयो किं कल्पते मातुरदोक्षजागसे किमस्ति नास्ति व्यपदेशभूषितम् तवास्ति कुक्षे कियदप्यनन्तः जगत्त्रयन्तो दधि सम्प्लवोधे नारायणस्योद्धरणाभिनालात् विनिर्गतो जस्त्विवाग्निमय मृषा किन्त्वीश्वरत्वन्न विनिर्गतोऽस्मि नारायणस्त्वं न हि सर्वदेहिनाम् आत्मस्यादि सखिललोकसाक्षी नारायणोऽङ्गं नरभूजलायनत् तच्चापि सत्यं न तवैव माया तच्छे जलस्तं तव सज्जगद्वपुः किं मे न दृष्टं भगवंस्तथैव किं वा सुदृष्टं हृदि मे तदैव किं नो सपद्येव पुनर्व्यदर्शी अत्रैव माया धमनावतारे ह्यस्य प्रपञ्चस्य बहिस्फुटस्य कृत्नस्य चान्तर्जठरे जनन्या माया त्वमेव प्रकटीकृतं ते यस्या कुक्षविदं सर्वं सात्मं पाति यदा तदा तत्त्वय्यपि हा तत्सर्वं किमिदं मायया विना अद्यैव त्वद्धृतेस्य किं मम न ते माया त्वमादर्शितम् एकोऽसि प्रथमं ततो वरज सुहृदस्व समस्तापि तावन्तोऽसि चतुर्भुजा सदखिलैः साकं मायोपासिता तावन्येव जगन्त्यभूस्तदमितं ब्रह्मद्वयं शिष्यते अजानतं तत्त्वपदविमानात्मन्या आत्मात्मानभासि वितत्यमायं सृष्टा विवाहं जगतो विधाना
इव त्वमेषोऽन्त इव त्रिनेत्रः सुरेश हृषीश्वास तदैव नुष्वपि तिर्यक्षुयात् स्वपिते जनस्य जन्मा सतं दुर्मदनिग्रहाय प्रभो विधात सदनुग्रहाय च को वेत्ति भूमान् भगवन् परात्मन् योगीश्वरोऽतिर्भवति त्रैलोक्यं क्वा वा कदं वा कति वा कदेति विस्तारयन् क्रीडसि योगमायं तस्मादिदं जगत्सशेषमत्सत्स्वरूपं स्वप्नाभमस्तीदीशनं पुरु दुःखं त्वय्येव नित्या सुखबोधनावनन्ते माया तव उद्यदपि यत् दिवावभाति एकस्त्वमात्मा पुरुषः पुराणः सत्य स्वयं ज्योतिरनन्त आद्यः नित्योऽक्षरोऽजस्रसुको निरञ्जनः पूर्णद्वयो मुक्त उपादितु मृतः एवं विदत्वां सकलात्मनामपि स्वात्मानमात्मात्मतया विचक्षते गुर्वर्कलब्धोपनिषत्सु चक्षुषा एते तरन्तीव भवानृताम्बुधिम् आत्मानमेवात्मतया विजानतां तेनैव जातं निखिलं प्रपञ्चितं ज्ञानेन भूयोऽपि च तत्प्रलीयतेर्ज्वामहेर्भोगभवाभवो यथा अज्ञानसंज्ञौ भवबन्धमोक्षौ द्वौ नामनान्यौ स्तरुतज्ञभावात् अजस्रचित्यात्मनि केवले परे विचार्यमाने तरणाविवाहनि त्वमात्मानं परं मत्वा परमात्मानमेव च आत्मा पुनर्बहिर्मुख्य अहोज्ञजनता ज्ञता अन्तर्भवेनन्त भवन्तमेव हेत्याप्यजन्तो मृगयन्ति सन्तः असन्तमप्यन्त हिमन्तरेण सन्तं गुणं तं किमुयन्ति सन्तः अधापि ते देव पदाम्बुजद्वया प्रसादलेसानुगृहीत एव हि जानाति तत्त्वं भगवान् महिम्नो न चान्य एकोऽपि चिरं विचिन्वन् तथास्तु मे नादस भूरिभागौ भवेत्र वान्यत्र तु वातिरश्याम् एनाहमेकोऽपि भवज्जनानां भूत्वा निषेवे तव पादपल्लवम् अहोतिदन्या व्रजघोरमन्यः स्तन्यामृतं पीतमतीव ते मुदा यासां विभो वत्सतरात्मजात्मना यत्तृप्तयेध्यापि न चालमध्वरः अहो भाग्यं नन्दगोपव्रजौकसं यन्मित्रं परमानन्दं पूर्णब्रह्म सनातनम् येषां तु भाग्यमहिमाच्युत तावदास्तम् एकादशैव हि वयं बत भूरिभागः एतादृशी कचशकैरसकृत् पिबामः शरद्वयोङ्ग्रोधजमध्वमतासवं ते तद्भूरिभाग्यमिह जन्म किमाप्यटव्यं यद्गोकुलेऽपि कदमाङ्घ्रिरजोऽभिषेकं यज्जीवितं तु निखिलं भगवान् मुकुन्दस्त्वद्यापि यत्पदरजः श्रुतिमुख्यमेव येषां कोशनिवासिनामुत भवान् किं देवरातेति नास् चेतो विश्वफलात् फलं तत्परं कृत्यप्यायन्मुह्यति सद्वेषाधिव पूतनापि सकुला त्वामेव देवा पिता यद्धमार्द सुहृति प्रियतात्मतनया प्राणश्रायस्त्वत्कृते तावद्रागदयस्तेन तावत् कारागृहं गृहं तावन्मोहाङ्घ्रिनिगडो यावत् कृष्णन ते जनः प्रपञ्चं निष्प्रपञ्चोऽपि विडम्बयसि भूतले प्रपन्न जनतानन्दसन्दोहं प्रतितुं प्रभो जानान्त एव जानान्तो किं बाहुक्यन मे प्रभो मनसो वपुषो वाचो वैभवं तव गोचरः अनुजानीहि मां कृष्णं सर्वं त्वं वेत्सि सर्वदृक् त्वमेव जगतां नादो जगद्देदत्तवार्पितम् श्रीकृष्ण वृष्णिकुलपुष्करजोषधायिन् क्ष्मानिर्जरद्विजपसुधादिवृद्धिकारिन् उद्धर्म सार्वरहराक्षितिराक्षसदृक् आकल्पमार्गमर्हन् भगवन्नमस्ते हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। ग्रंथराज श्रीमद्भागवतम भगवद्गीता की जय। चौराग्रगण्य पुरुषाष्टकम्।